जय गणेश जय गणेश जय गणेश पाहि मां। जय गणेश जय गणेश जय गणेश रक्ष मां। जय गणेश पाहि मां। जय गणेश रक्ष मां। जय गणेश पाहि मां। जय गणेश रक्ष मां। जय गणेश पाहि मां। जय गणेश रक्ष मां। जय गणेश जय गणेश जय गणेश पाहि मां। जय गणेश जय गणेश जय गणेश रक्ष मां। जय गणेश पाहि मां। जय गणेश रक्ष मां। जय गणेश पाहि मां। जय गणेश रक्ष मां। सिद्धिविनायकमूर्ति की जय। कल्लोलसिता अमृताब्धिलहरी मध्ये विराजन्मणिद्वीपे कल्पकवाटिका परिवृते कादम्बवाट्योज्ज्वले रत्नस्तम्भसहस्रनिर्मित सभामध्ये विमानोत्तमे चिन्तारत्नविनिर्मितं जननि ते सिंहासनं भावये। सिंहासनं भावये। येणां कानलभानुमण्डलसत् श्रीचक्रमध्ये स्थितां बालार्कद्युतिवासुरां करतलैः पाशाङ्कुशौ बिभ्रतीं चापो बाणमपि प्रसन्नवदनां कौसुम्बवस्त्रान्विदां तां त्वां चन्द्रकलावतं समकुटां चारुस्मितां भावये। ईशानाधिपदं शिवैकफलकं रत्नासनं ते शुभं पाद्यं कुङ्कुमचन्दनादिभरितैः अर्घ्यं सरत्नाक्षतैः शुद्धैराचमनीयकं तव जलैर्भक्त्या मया कल्पितं कारुण्यामृतवारिदे तदखिलं सन्तुष्टये कल्प्यताम् आं लक्ष्ये योगिजनस्य रक्षितजगज्जाले विशाले क्षणे प्रालेयाम्बुपटीरकुङ्कुमलसत् कर्पूरमिश्रोदकैः गोक्षीरैरपि नारिकेलसलिलैः शुद्धोदकैर्मन्त्रितैः स्नानं देवि धियामयैतदखिलं सन्तुष्टये कल्प्यताम्। ह्रीङ्काराङ्कितमन्त्रलक्षिततनो हेमाचलात् सञ्चितैः रत्नैरुज्ज्वलमुत्तरीयसहितं कौसुम्बवर्णां सुखं मुक्ता सन्ततियज्ञसूत्रममलं सौवर्णतन्तुद्भवं दत्तं देवि धिया मयैतदखिलं सन्तुष्टये कल्प्यतां। सन्तुष्टये कल्प्यतां। सन्तुष्टये कल्प्यतां। हंसैरप्यतिलोभनीयगमने हारावलीमुज्ज्वलां हिन्दोळ हिन्दोळ हिन्दोळ। विलसद्युतिहीरपूरिततरे हेमाङ्गते कङ्कणे मञ्जीरो मणिकुण्डले मकुटमप्यर्धेन्दुचूडामणिं नासामौक्तिकमङ्गुलीयकटकौ काञ्चीमपि स्वीकुरु काञ्चीमपि स्वीकुरु। सर्वाङ्गे घनसारकुङ्कुमघन श्रीगन्धपङ्काङ्कितं कस्तूरीतिलकं च पालपलके गोरोचनापत्रकं गण्डादर्शनमण्डले नयनयोर्दिव्याञ्जनो तेञ्चितं कण्ठाब्जे मृगनाभिपङ्कममलं त्वत्प्रीतये कल्प्यतां त्वत्प्रीतये कल्प्यतां। कल्हारोत्पलमल्लिका मरुवकैः सौवर्णपङ्केरुहैः जातीजम्बकमालती वगुलकैः मन्दारकुन्दादिभिः केतक्या करवीरकैर्बहुविधैः क्लुप्तास्रजोर्मालिका सङ्कल्पेन समर्पयामि वरदे सन्तुष्टये गृह्यतां सन्तुष्टये गृह्यतां सन्तुष्टये गृह्यतां। हन्तारं मदनस्य नन्दयसि अङ्गैरनङ्गोज्ज्वलैः ये भृङ्गावलिनीलकुन्तलभरैः बध्नासि तस्याशयं तानि तवाम्ब कोमलतरान् आमोदनीला गृहाणि आमोदाय दशाङ्गुगुग्गुलुघृतैर्धूपैरहं धूपये धूपैरहं धूपये। लक्ष्मीमुज्ज्वलयामि रत्ननिवहोत् भास्वत्तरे मन्दिरे मालारूपविलम्बितैर्मणिमयस्तम्भेषु सम्भावितैः चित्रैर्हाटकपुत्रिकाकरधृतैर्गव्यैर्घृतैर्वर्धितैः दिव्यैर्दीपगणैर्धिया गिरिसुते सन्तुष्टये कल्प्यतां। ह्रीङ्कारीश्वरी तप्तहाटकघृतैर्स्थालीसहस्रैर्भृतं दिव्यान्नं घृतशूपशाकभरितं चित्रान्नभेदं तथा दुग्धान्नं मधुशर्करादधियुतं माणिक्यपात्रे स्थितं माषाभूपसहस्रमम्बसफलं नैवेद्यं आवेदये नैवेद्यं आवेदये। सच्चायै वरकेदकीतलरुचा ताम्बूलवल्लीदलैः पूगैर्भूरिगुणैः सुगन्धिमधुरैः कर्पूरकण्ठोज्ज्वलैः मुक्ताचूर्णविराजितैर्बहुविधैः वक्त्राम्बुजामोदितैः पूर्णा रत्नकलाचिका तव मुदे न्यस्ता पुरस्तादु मे। कन्याभिर्कमनीयकान्तिभिरलङ्कारामलारात्रिका पात्रे मौक्तिकचित्रपङ्क्तिविलसत् कर्पूरदीपालिभिः ततताळमृदङ्गगीतसहितं आ आ। तत्ताळ मृदङ्गगीतसहितं तत्ताळ मृदङ्गगीतसहितं नृत्यत्पदाम्बोरुहं मन्त्राराधनपूर्वकं सुनिहितं नीराजनं गृह्यतां नीराजनो गृह्यतां। लक्ष्मीर्मौक्तिक लक्षकल्पितसितश्चत्रं तु दत्ते रसात् इन्द्राणी चरतिश्च चामरवरे दत्ते स्वयं भारती वीणामेन विलोचनात् सुमनसां नृत्यन्ति तत्रागवत् भावैराङ्किकसाध्विकैः स्फुटरसं मातस्तथा कर्ण्यतां। ह्रीङ्कारत्रयसम्पुटेन मनुनो उपास्येत्रैः मौलिभिः वाक्यैर्लक्ष्यतनो तव स्तुतिविदौ को वा क्षमेताम्बिके सल्लापास्तुतयः प्रदक्षिणसतं सञ्चारये वा स्तुति संवेशो मनसः समाधिरखिलं त्वत्प्रीतये कल्प्यतां त्वत्प्रीतये कल्प्यतां। श्रीमन्त्राक्षरमालया गिरिसुतां यः पूजये चेतसा सन्ध्यासु प्रतिवासरं सुनियतस्तस्यामलं स्यान्मनः चित्ताम्बोरुहमण्टपे गिरिसुता नृत्यं विदत्ते रसात् वाणी वक्त्र सर्वोरुहे जलदिजा गेहे जगन्मङ्गला। इति गिरिवरपुत्री पादराजीवभूषा भुवनममलयन्ती सूक्तिसौरभ्यसारैः शिवपदमकरन्दस्यन्दिनीयं निबद्धा मदयतु कविभृङ्गान् मातृका पुष्पमाला मदयतु कविभृङ्गान् मातृका पुष्पमाला। सर्वमङ्गल श्री राजराजेश्वरी सर्वमङ्गल श्री राजराजेश्वरी सन्ततं पातु मां सर्वजीवेश्वरी सर्वमङ्गल श्री राजराजेश्वरी सन्ततं पातु मां सर्वजीवेश्वरी सर्वमङ्गल श्री राजराजेश्वरी। सर्ववशीकर त्रैलोक्यमोहन सर्ववशीकर त्रैलोक्यमोहन चक्रनिवासिनी साम्राज्यशालिनी सर्ववशीकर त्रैलोक्यमोहन चक्रनिवासिनी साम्राज्यशालिनी सर्वमङ्गल श्री राजराजेश्वरी सन्ततं पातु मां सर्वजीवेश्वरी सर्वमङ्गल श्री राजराजेश्वरी। श्रीपुरनगरविहारनिवासिनी श्रीचक्रार्चितपीठप्रकाशिनी श्रीपुरनगरविहारनिवासिनी श्रीचक्रार्चित पीठप्रकाशिनी श्रीकामेश्वर हृदयविहारिणी श्रीकामेश्वर हृदयविलासिनी श्रीविद्यामन्त्र स्वरूपिणी चिन्मयी श्रीकामेश्वर हृदयविलासिनी श्रीविद्यामन्त्र स्वरूपिणी चिन्मयी सर्वमङ्गल श्री राजराजेश्वरी सन्ततं पातु मां सर्वजीवेश्वरी सर्वमङ्गल श्री राजराजेश्वरी। श्रीललिते शिवसहिते अम्ब श्रीललिते शिवसहिते श्रीचक्रवासिनि शिवकामसुन्दरी श्रीचक्रवासिनि शिवकामसुन्दरी श्रीललिते शिवसहिते अम्ब श्रीललिते शिवसहिते।